यस्मादिदं जगदुदेति चतुर्मुखाद्यं यस्मिन्नवस्थितमशेषमशेषमूले यत्रोपयाति विलयं च समस्तमन्ते दृग्गोचरो भवतु मेऽद्य दीनबन्धुः चक्रं सहस्रकरचारुकरारविन्दे गुर्वी गदाधरवरश्च विभाति यस्य पक्षीन्द्रपृष्ठपरिरोपितपादपद्मो दृग्गोचरो भवतु मेऽद्य दीनबन्धुः सलिले निमग्ना नग्ना च पाण्डववधूः स्थगितादुकूलैः सम्मोचितो जलचरस्य मुखाद् गजेन्द्रो दृग्गोचरो भवतु मेऽद्य दीनबन्धुः यस्यात्र दृष्टिवशतस्तु सुराः समृद्धिं कोपेक्षणेन दनुजा विलयं व्रजन्ति भीताश्चरन्ति च यतोऽर्कयमानिलाद्या दृग्गोचरो भवतु मेऽद्य दीनबन्धुः गायन्ति सामकुशलायमजं मखेषु ध्यायन्ति धीरमतयो यतयो विविक्ते पश्यन्ति योगिपुरुष पुरुषं शरीरे दृग्गोचरो भवतु मेऽद्य दीनबन्धुः आकाररूपगुणयोगविवर्जितोऽपि भक्तानुकम्पननिमित्तगृहीतमूर्ति यः सर्वगोपीकृतशेषशरीरशय्यो दृग्गोचरो भवतु मेऽद्य दीनबन्धुः यस्याङ्घ्रिपङ्कजमनिद्रमुनीन्द्रबृन्दैराराध्यते भवदवानलदाः शान्त्यै सर्वापराधमविचिन्त्य ममाखिलात्मा दृग्गोचरो भवतु मेऽद्य दीनबन्धुः यन्नामकीर्तनपरश्वपचोऽपि नूनं हित्वाखिलं कलिमलं भुवनं पुनाति दग्ध्वा ममाघमखिलं करुणेक्षणेन दृग्गोचरो भवतु मेऽद्य दीनबन्धुः दीनबन्ध्वष्टकं पुण्यं ब्रह्मानन्देन भाषितं पतेः प्रयतो नित्यं तस्य विष्णुः प्रसीदति दृग्गोचरो भवतु मेऽद्य दीनबन्धुः